इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रस्य शिरडीनगरे 7,500 कोटिरूप्यकाणां विभिन्नानां विकासात्मक परियोजनानां शुभारम्भं कृतवान्। सेनाप्रमुखः मनोज पाण्डे प्रोक्तवान् यत् भारतीय सैन्यबलम् आत्मनिर्भरं भवितुं वैदेशिक आयाते निर्भरताम् अधिकाधिकं सीमितं करोति। अमेरिकायाः राष्ट्रपति जो बाइडेनः प्रावोचत् यत् भारत पश्चिम एशिया यूरोपाणां मध्ये आर्थिक वाणिज्य मार्गस्य प्रगतिः इस्राएल देशोपरि हमासस्य आक्रमणस्य कारणं भवितुं शक्नोति। अपि च हांगझौ इत्यत्र एशिया पैरा क्रीडा स्पर्धासु भारतीय क्रीडकैः 18 स्वर्णपदकैः 24 रजतपदकैः 39 कांस्यपदकैः च सह 81 पदकानि समर्जितानि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रस्य शिरडीनगरे 7,500 कोटिरूप्यकाणां विभिन्न विकासपरियोजनानां शुभारम्भं कृतवान्। अस्मिन् अवसरे प्रधानमन्त्रिणा नमो शेतकारी महासम्मान निधि योजना अपि समारब्धा। अनया योजनया महाराष्ट्रे प्रधानमन्त्री कृषक सम्मान योजनायाः 86 लाख लाभार्थिनः लाभान्विताः भविष्यन्ति। सेनाप्रमुखः मनोज पाण्डे प्रोक्तवान् यत् भारतीय सैन्यबलम् आत्मनिर्भरं भवितुं वैदेशिक आयाते निर्भरताम् अधिकाधिकं सीमितं करोति। नवदिल्ल्यां चाणक्य डिफेन्स डायलॉग इत्यस्य पूर्वावलोकन कार्यक्रमे सेनाध्यक्षः प्रोक्तवान् यत् रक्षाबलैः आन्तरिकसुरक्षायाः समस्याः यथाबलं सम्मुखीकृताः। स स्पष्टम् अकरोत् यत् सैन्यबलेन परिवर्तनस्य 5 महत्त्वपूर्णस्तम्भाः परिभाषिताः कृताः, येषु सेनायाः पुनर्गठनम्, आधुनिकीकरणं, प्रौद्योगिकी संचार कार्यप्रणालीनां सुदृढीकरणम्, एकीकरणं, मानव संसाधन प्रबन्धनं च सम्मिलिताः सन्ति। अमेरिकायाः राष्ट्रपति जो बाइडेनः प्रावोचत् यत् भारत पश्चिम एशिया यूरोपाणां मध्ये आर्थिक वाणिज्य मार्गस्य प्रगतिः इस्राएल देशोपरि हमासस्य आक्रमणस्य कारणं भवितुं शक्नोति। श्री बाइडेनः वाशिंगटने ऑस्ट्रेलियायाः प्रधानमन्त्रिणा एंथनी एल्बनीज़ इत्यनेन सह संयुक्त संवाददात्री सम्मेलनं संबोधयति स्म। रक्षामन्त्री राजनाथ सिंहः वैश्विक सुरक्षा परिदृश्ये नवीनानां समस्यानां प्रभावशाली रीत्या निवारणाय परिचालन सज्जतायाः सुदृढीकरणे बलं प्रदत्तवान्। असौ सशस्त्र सेनानां सैन्याभियानानां समन्वित कार्यान्वयने अपि बलं प्रदत्तवान्। श्री सिंहः अद्य नवदिल्ल्यां वायुसैन्य प्रमुखाणां द्विदिवसीय सम्मेलनस्य उद्घाटनं विहितवान्। रक्षामन्त्रिणा वायुसैन्य प्रमुखैः तीव्रगत्या परिवर्तितायां वैश्विक भूराजनीतिक स्थितौ दृष्टिसाधनाय भारतस्य सन्दर्भे च तस्याः मूल्याङ्कनाय अपि कथितवान्। अत्रावसरे श्री सिंहः हिमाचलप्रदेशे, सिक्किमे अन्य जलप्लावित प्रभावित क्षेत्रेषु च वायुसेनया विहितानां प्रशंसनीय कार्याणाम् उल्लेखं कृतवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायंकाले गोवानगरं गमिष्यति, यत्र सः मडगांव इत्यत्र 37तमायाः राष्ट्रियक्रीडायाः उद्घाटनं करिष्यति। सः क्रीडायां भागं गृह्णवन्तः क्रीडकान् अपि सम्बोधयिष्यति। ध्यानास्पदं वर्तते यत् गोवानगरे प्रथमवारं राष्ट्रियक्रीडायाः आयोजनं भवति। नवम्बर मासस्य 9 दिनाङ्के क्रीडायाः समाप्तिः भविष्यति। देशस्य 10,000 क्रीडकाः 28 स्थलेषु 43 अधिकासु क्रीडाविधासु स्पर्धिष्यन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यति। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
जम्मूकश्मीरराज्यस्य भारते विलयस्य 670तमः विलयदिवसः अद्य सम्पूर्णे केन्द्रशासितप्रदेशे उत्साहेन सह मान्यते। विलयदिवसस्य अतीवं महत्त्वं विद्यते। 47-उत्तर-90-शततमाब्दे अद्यैव दिवसे जम्मूकश्मीरस्य महाराजा हरिसिंहः विश्वस्य बृहत्तमं लोकतन्त्रम् अङ्गीकुर्वन् विलयसन्धिपत्रे हस्ताक्षरम् अकरोत्। अस्मिन् अवसरे अनेके कार्यक्रमाः आयोज्यन्ते। विलयदिवसम् अधिकृत्य अद्य केन्द्रशासितप्रदेशे सार्वजनिक अवकाशः समुद्घोषितः। अवधेयं यत् 19-द्विसहस्रतमाब्दस्य अगस्त मासस्य 5 दिनाङ्के 70+300 इति अनुच्छेदस्य 35 इत्यस्य अनुच्छेदस्य च निरस्तीकरणस्य अनन्तरं 20+20-शततमाब्दे प्रथमवारम् अस्मिन् दिवसे सार्वजनिक अवकाशस्य घोषणा कृता आसीत्। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोक्तवान् यत् शंघाई सहयोग संघटनम् अन्ताराष्ट्रियविधिसिद्धान्तानां कठोरतया अनुपालनं कृत्वा सम्प्रभुता क्षेत्रीय अखण्डतायोः सम्मानं कृत्वा च क्षेत्रे स्थिरतां समृद्धिं च संवर्धयितुं पारस्परिकरूपेण कार्यं कुर्यात्। अद्य बिश्केक इत्यत्र शंघाई सहयोग संघटनस्य शासकीयाध्यक्षाणां परिषदः 22तमं सत्रं सम्बोधयन् डॉक्टर जयशंकरः कथितवान् यत् भारतं स्थायि पारस्परिकरूपेण लाभप्रदवित्तीयरूपेण च समुचित समाधानाय सदस्यदेशैः सह सहभागित्वं वाञ्छति। तेनोक्तं यत् देशः मूल्यपरिधौ 10 निर्यातकेषु एको वर्तते। अपि च अस्य संघटनक्षेत्रस्य अन्तिके व्यापारसंशोधनाय सुदृढसंयोजनस्य आधारभूतसंरचनायाश्च आवश्यकतायां बलं प्रदत्तवान्। मेरी माटी मेरा देश इति अभियानस्य अन्तर्गतं नवदिल्लीम् आगन्तुं प्रतिनिधिमण्डलानां कृते देशस्य सर्वत्र अमृतकलश विशेष रेलयानानि प्रचलन्ति। एतानि रेलयानानि श्वः आरभ्य नवदिल्लीं गन्तुम् आरप्स्यन्ते। अस्य अभियानस्य अन्तर्गतं केरलस्य राज्यपालः आरिफ मोहम्मद खानः अद्य तिरुवनन्तपुरं नगरस्य राजभवने आयोजिते कार्यक्रमे युवकेभ्यः स्वयंसेवकेभ्यः कलशं समर्पितवान्। केन्द्रीय विदेश राज्यमन्त्री वी मुरलीधरन् श्वः राज्यस्य राजधान्याम् अमृतकलशयात्रायाः ध्वजोत्तोलनं करिष्यति। राज्यस्य 250-उत्तरैकशतं प्रखण्डेभ्यः संगृहीताः मृण्मयकलशाः राष्ट्रियस्तरस्य आयोजनार्थं दिल्लीं प्रति नेष्यन्ते। महाराष्ट्रस्य नागपुरमण्डलतः 71 अमृतकलशाः अद्य मुम्बई मार्गेण दिल्लीं प्रेषिताः। जम्मूकश्मीरे किश्तवाड़ मण्डलस्य वरिष्ठाद् आरक्षि अधीक्षकः खलील पोसवालः अद्य उपायुक्तकार्यालये नोडल पदाधिकारिणे कलशं समर्पितवान्। अवधेयं यत् आराष्ट्रं संगृहीतायाः अमृतिकायाः उपयोगेन राष्ट्रियराजधान्याम् अमृतवाटिका नामकम् अद्वितीयम् उद्यानं निर्मितं भविष्यति। इन्द्रसेन रेड्डी नल्लू इत्यनेन अद्य त्रिपुरा राज्यस्य राज्यपालपदस्य शपथवचनं स्वीकृतम्। त्रिपुरा उच्चन्यायालयस्य मुख्यन्यायाधीशेन अपरेश कुमारसिंहेन श्री नल्लू इत्यस्मै शपथवचनं प्रदत्तम्। अस्मिन् अवसरे मुख्यमन्त्री डॉक्टर माणिक साहा तस्य च मन्त्रिपरिषदः अनेके सदस्याः उपस्थिताः आसन्। हांगझौ इत्यत्र एशिया पैरा क्रीडास्पर्धासु भारतेन इण्डोनेशियायाम् 18-उत्तर-2000तमाब्दे आयोजितं 270 पदकानां स्वकीयं सर्वश्रेष्ठप्रदर्शनं विहाय अधुनापि स्वोत्कृष्टप्रदर्शनं प्रवर्तते। भारतीयक्रीडकैः 18 स्वर्णपदकैः 24 रजतपदकैः 39 कांस्यपदकैः च सह 81 पदकानि समर्जितानि। इति वार्ताः।